हरि ओम्। आरो सूर्य श्रोतॄणां सर्वेषां स्वागतं। सर्वेभ्यः नमः। व्यासविरचिता महाभारतान्तर्गत विष्णुसहस्रनामस्तोत्रम्। एतस्यापि प्रतिपदार्थं पूर्वं वयं कृतवन्तः। तत्र मम विद्यार्थिनः पृष्टवन्तः इति। तत्र कोविड् समये एतस्य मुद्रणम् आसीत्। तस्यापि कानिचन सेलेक्टेड् आडियोस् अत्र आरोसूर्यमध्ये अप्लोड् कुर्वन्तः स्मः। एतदपि उपयोगं कुर्वन्तु इति प्रार्थये। एतस्य मूलं शङ्करभाष्यं, किन्तु अर्थकथनसमये व्याकरणविषये किमपि विशेष अवधानं किमपि नासीत्। बालाः सरलसंस्कृतेन एतस्य अवगमनं प्राप्नुयुः, ते अवगच्छन्तु इति एव प्रयत्नः आसीत्। अतः तेलुगु वाळ्ळु कूडा यत्किञ्चित् संस्कृतज्ञानमस्ति चेदपि ఏమాత్రం సంస్కృత జ్ఞానం ఉన్నవాళ్ళు కూడా ఇది అర్థం చేసుకోగలరు, వాళ్ళు కూడా వినే ప్రయత్నం చేయొచ్చు. అందుకని ఈ విష్ణు కానీ అద్భుతంగా ఉందండి ఇది కూడా. అందుకని విష్ణు సహస్రనామ స్తోత్రం కూడా అందరూ కూడా ఆదరిస్తే చాలా బాగుంటుంది. శంకరాచార్యుల గారి భాష్యం ఆధారంగా చేసుకున్నాం కనుక ఇందులో అక్కడక్కడ ఉపనిషత్తుల విషయం, వేద విషయాల్లో కూడా చర్చలు వచ్చాయి. శృతి స్మృతి రెండు కూడా తలుచుకుంటూ చేశాము. కాకపోతే పిల్లలతోటి చర్చిస్తూ జరిగినట్టుగా ఉంటాయి. అక్కడక్కడ కొంచెం ఏదో కాస్త వినోదంగా మాట్లాడుకున్నవి ఉంటాయి. వాళ్ళు అడిగిన వాటికి సందేహాలు నివృత్తి చేసినవి ఉంటాయి. అందుకని సాధారణంగా ఇది కూడా అందరూ కూడా ఆస్వాదించగలరు, మీ అందరికీ ఉపయోగపడాలి అని కోరుకుంటూ ఇది కూడా పంపిస్తున్నాము. శ్రద్ధగా వినగలరు. నమో నారాయణాయ. విష్ణు సహస్రనామం చతుష్పంచాశత్ గచ్చామः. అంటే 350 एकवारं वक्तव्यं वा नावश्यकमिति भाति. उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः शरीरभूतभृद्भोक्ता कपीन्द्रो भूरिदक्षिणः. अत्र उत्तरः इत्युक्ते उत्तारयति इति, गोपतिः इत्युक्ते गो इत्युक्ते भूमिः इति वा गावः इति वा तेषां प्रभुः इति, गोप्ता इत्युक्ते रहस्यरूपेण भवति इति, ज्ञानगम्यः इत्युक्ते ज्ञानमार्गेण ये गच्छन्ति ते एव एतं ज्ञातुं शक्नुवन्ति, अन्ये नावगच्छन्ति इति. पुरातनः इत्युक्ते सनातनः, सर्वदा तस्य कालेन तं निर्णेतुं न शक्नुमः. शरीरभूत भृद्भोक्ता इत्यादिकं. शरीरभूत इत्युक्ते प्राणिनां तत्र निर्माणकर्ता इति वा, निर्माणे अपि सः भवति इति वा. अनन्तरं भोक्ता सर्वम् अनुभवति इति. कपीन्द्रः, कपि शब्दस्यापि वयं वराहः अन्यत् किं वानरः इति शब्दद्वयम् उक्तवन्तः. वानराणां प्रभुः इति वा, वराहरूपेण भूमेः रक्षणं कृतवान् इति वा. ओके, एतत् सर्वं. भूरि दक्षिणः इत्युक्ते विशेष यज्ञसमये विशेषरूपेण दक्षिणं ददाति. ओके, इत्यादिकं वयं पठितवन्तः खलु. अग्रे गच्छामि वा. सोमपोमृतपः इत्युक्ते सोमपः अमृतपः. ओके, सोमपोमृतः सोमः पुरुजित् पुरुषोत्तमः विनयो जयः सत्यसन्धो दाशार्हः शातिः. पुनः पश्यन्तु. सोमपो अमृतपः सोमः पुरुजित् पुरुषोत्तमः विनयो जयः सत्यसन्धो दाशार्हः सात्वतां पतिः इति श्लोकः अस्ति. सोमपः सोमरसं पिबति. सोमरसः इत्युक्ते किं? यज्ञयागादिकं यत्र भवति, यत् भवति ततः यत् तत्र तीर्थम् इति वा किं वा, ततः यत् रसं भगवतः
तत् यद् आगच्छति तत्र यत् रसम् उपयोगं कुर्वन्ति तस्य सोमरसः इति अस्ति। इत्युक्ते वयं यत् तस्मिन् स्थापयामः, कमपि देवस्य आवाहनं कृत्वा वयं तस्मिन् अस्माकं यज्ञसम्बन्धी सर्वमपि स्थापयामः। ततः यं देवं वयम् आह्वयामः सः देवः आगत्य ततः तस्य आहारं स्वीकरोति, तदेव सोमरसः इत्युक्ते। ओके, विष्णुः वयं यं देवम् आह्वयामः, ओके, तस्मिन् देवे सः एव आगत्य तत् रसं स्वीकरोति इति सोमपः। सोमरसं यस्मिन् यज्ञे यं देवम् आह्वयामः तस्मात् देवात् इत्युक्ते तस्मिन् देवे एव एषः स्थित्वा सोमरसं स्वीकरोति इति। स्पष्टं वा? सोमपः सोमरसं पिबति इति सोमपः। अनन्तरम् अमृतपः अमृतं पिबति। किम् अमृतं पिबति इत्युक्ते यदा राक्षसानां देवानां विवादः आसीत्, यदा अमृतमागतं तदा राक्षसान् किमपि मायां कृत्वा देवतानां कृते एव अमृतं सर्वमपि दत्त्वा तस्मिन् एषः अपि देवैः सह अमृतं पीतवान् इति भगवान्। अतः अमृतपः अमृतं पीतवान् इति। तृतीयं नाम अस्ति सोमः। सोमः इत्युक्ते केवलं चन्द्रः इति अर्थः। अत्र चन्द्ररूपेण ओषधीनां पोषणं करोति। ओके, केवलं चन्द्रस्य प्रभावेण केचन तत्र अस्माकम् आयुर्वेदसम्बन्धि वा कानिचन वृक्षाणि तत्र सस्यानि चिन्न मोक्कलैन् आयुर्वेद मेडिसिनल् प्लांट्स् इति वदन्ति वा किं वा, तत्सर्वम् औषधः इत्युक्ते तम् औषधी सम्बन्धि औषधयः अत्र। ओके, तान् सर्वान् पोषयति चन्द्र। अतः మరి పర్వతాల మీద నీళ్లు ఎవరిస్తున్నారండి? यदि तत्र कुत्रचित् पर्वतात् सञ्जीवनी पर्वतम् इति अस्ति, ततः एकं पत्रम् आनीय पर्वतं सर्वम् आनीय एकेन पर्णेन लक्ष्मणं पुनर्जीवितं कृतवान् इत्युक्ते ते सर्वे कथं जीवन्ति, तत्र सस्यानि प्लांट्स् सर्वमपि कथं तेषां जीवनं, तेषां कृते चन्द्रः यदा आगच्छति चन्द्रस्य प्रकाशद्वारा ओषधीनां कृते तत्र पोषणं भवति। ओके, अतः ओषधीः पोषयति। ఇక్కడ చూడండి విషయం अन्यदपि एकम् अर्थं शङ्करभाष्ये दत्तं। सोमः इति तत् सन्धिं करोति स योगः उमा, योगः इत्युक्ते प्लस् स योगः उमा इति सोम इति शब्दः सोमः इत्युक्ते अत्र किं वदन्ति, अन्यद् एकम् अर्थमस्ति उमा इत्युक्ते पार्वती, उमा सहितः इति अपि अन्यदर्थमस्ति। ओके, सोमः इत्युक्ते चन्द्रः ओषधीः पोषयति इति एकः अर्थः। अपरः अर्थः अस्ति उमा पार्वत्या सह भवति। ओके, पार्वत्याः पुरुषः इति अपि अन्यदर्थं। पार्वत्या सहितः इत्युक्ते शिवस्वरूपः अपि एषः एव। हरिः हरः हरिहरुलु समानं। हरि इत्युक्ते विष्णुः, हरा इत्युक्ते शिवुडु। ओके, अतः शिवस्वरूपः अपि विष्णुः एव इति सोमशब्दस्य अर्थद्वयं वदन्ति। अनन्तरं पुरुजित् इत्युक्ते पुरान् सर्वान् अपि जितवान् इत्युक्ते अनेकान्। वयं कदाचित् वयं पूर्वमपि आगतम् एतादृशं नाम। त्रिपुरासुरः इति एकं राक्षसं एषः जितवान् इति कृत्वा पुरुजित् इति नाम आसीत् इति पूर्वमपि एतादृशं वयं पठितवन्तः। पुरुसत्तमः, अत्र सत्ता इति शब्दस्य एक्सिस्टेन्स् इति वयं स्वीकर्तुं शक्नुमः। जीवः इति इत्युक्ते पुरु इत्युक्ते अत्र अस्मिंश्चित् प्रान्ते वा प्राणी देहवान् इति। ओके, पुरुषेषु वसति इति पुरुसत्तमः। पुरुषोत्तमः इत्युक्ते पुरुषेषु
उत्तमः इति पुरुषोत्तमः। अत्र पुरुषोत्तमः इत्युक्ते पुरुषेषु अन्टे प्राणिषु प्राणिषु प्राणरूपेण अस्ति विश्वरूपः इति। अनन्तरं विनयः, नयः नयति इति शब्दात् आगतम् इति। ओके, अत्र दुर्जनान् शिक्षयति, दुर्जनान् दण्डयति। अतः यदि विनयमस्ति तर्हि दुर्जनानां दण्डनं कर्तुं शक्यते। ओके, विनयं कुत्र दर्शनीयं? सुजनाः अथवा सत्पुरुषाणां समीपे दर्शनीयं, न दुष्टानां समीपे विनयं न दर्शनीयम्। ओके, अत्र विनयः इति शब्दस्य दुर्जनानां शिक्षकः, अत्र शिक्षणम् इत्युक्ते दण्डनम् इति अर्थः। ओके, जयः सर्वदा जयं प्राप्नोति, समस्तभूतान् जितवान्। सत्यसन्धः इत्युक्ते तस्यः सत्यसङ्कल्पं करोति। ओके, धर्मरूपेण व्यवहरामि, एतस्य लोकस्य संरक्षणं करोमि इति यत् सङ्कल्पं करोति सः सत्यसन्धः। दाशार्हः, अत्र दाश योगः अर्धा इति, दाश प्लस् क्षम्यतां दाश प्लस् अर्हः, दाश अर्हः इति शब्दः अस्ति। अत्र दाश इति शब्दस्य अर्थं वदन्ति दानकरणम् इति। दानं कर्तुं योग्यः इत्युक्ते वयं यदि दद्मः सः स्वीकरोति अथवा सः दानं करोति, दानं कर्तुं सर्वथा सः अर्हः, तस्य अर्हता अस्ति। वयं यत् पृच्छामः यत् न पृच्छामः तत् किमपि सः अनुग्रहणं कर्तुं शक्नोति इति। दानस्य अर्हः इति अत्र भगवदुद्देशेन केवलं तस्य सङ्कल्पेन एव दानकार्यमपि प्रचलति इति। अन्यदपि अर्थः अस्ति इति शङ्कराचार्यभाष्ये वदन्ति, दाशार्हः इति एकं कुलम् अस्ति इति, एकं कश्चन कुलस्य नाम अस्ति। ओके, तेषां दाशार्हः इति। ओके, अत्र अतः तस्य कुलस्य रक्षणं करोति एषः इति दाशार्ह इति नाम अस्ति। ओके, अनन्तरं सात्वतां पतिः। सात्वत इति तु एकं तन्त्रशास्त्रम् अस्ति। ओके, सात्वत इति एकं तन्त्रशास्त्रम् अस्ति, तस्य नाम सात्वतम्। ओके, सात्वतम् इति साङ्ख्ययोगसम्बन्धी अस्ति तत्। तस्य साङ्ख्ययोगसम्बन्धी एतत् सात्वतानाम् एते सर्वेपि तस्य तदपि एकं कुलं, ते सर्वमपि आध्यात्मिकविषयाणां रचनां कृतवन्तः इति। सात्वतम् इति एकं कुलमस्ति, तस्य कुलस्य प्रभुः सात्वतां पतिः। सात्वतम् इत्युक्ते किम्? एकं तन्त्रशास्त्रम्। ओके, एकं तन्त्रम् इत्युक्ते किं? टेक्निकल् किमपि टेक्नालजि प्रायः तत्रैव तन्त्रम् इत्युक्ते। तन्त्रज्ञः इत्युक्ते इंजिनियर् इति वयं व्यवहारवाक्ये संस्कृतेन कल्पितः अपि एकः शब्दः अस्ति। ओके, इति अत्र स्पष्टं वा? अवगतं वा? सोमपः सोमरसं पिबति, अमृतपः अमृतं पिबति। ओके, सोमः चन्द्रस्वरूपः, पुरुजित् तत्र पुरान् सर्वान् जितवान् अथवा मनुष्यान् दुर्जनान् सः जितवान्। पुरुषोत्तमः इत्युक्ते विश्वरूपः सर्वेषु अस्ति। विनयः दुर्जनानां शिक्षकः। जयः समस्तभूतान् जितवान्। सत्यसन्धः सत्यसङ्कल्पः सत्यसङ्कल्पं करोति इति। अत्र सत्यसङ्कल्पः इति कश्चन श्रुतिः अस्ति इति, वेदेषु अपि कश्चन वाक्यम् अस्ति इति वदन्ति। भगवान् सत्यसङ्कल्पः इति। दाशार्हः, दाशार्हः इति दानस्य अर्हः इति, अथवा दाशार्हाः इति कश्चन कुलस्य नाम अपि अस्ति। एवमेव सात्वतां पतिः,
सात्वतम् इति एकं तन्त्रशास्त्रम्। ओके, तस्य पतिः प्रभुः, तस्य शास्त्रस्य प्रभुः अस्ति, अथवा तन्त्रशास्त्रं रक्षन्तः केचन जनाः सन्ति इत्युक्ते तदपि सात्वतम् एकः कुलम् अस्ति। ओके, तस्य कुलस्य योगक्षेमं करोति इति। ओके, स्पष्टं वा? अग्रे गच्छामि वा? जीवो विनयिता साक्षी मुकुंदो अमित विक्रमः अम्भोनिधिः अनंतात्मा महोदधिशयोऽन्तकः। जीवो विनयिता साक्षी मुकुंदो अमित विक्रमः अम्भोनिधिः अनंतात्मा महोदधिः यश महोदधिशयः अन्तकः। ओके, अत्र जीवः इत्युक्ते अस्माकं शरीरे क्षेत्ररूपेण सः तिष्ठति, सः अस्ति चेदेव अस्माकं जीवः अस्ति इति। ओके, जीवः इत्युक्ते भगवत्स्वरूपः। विनयिता तदेव किल, विनयिता साक्षी इति एकमेव पदम् इति अत्र भवन्तः अपि तत्र तथैव लिखन्तु। विनयिता साक्षी इत्युक्ते प्रजानां विनयस्वभावस्य साक्षी अस्ति। ओके, अत्र विनयः इत्युक्ते किं? भगवतः समीपे विनयेन ये व्यवहरन्ति, ओके, तान् सर्वान् साक्षीरूपेण परिशीलयति, पश्यति, विनयिता साक्षी इति। अमित विक्रमः, विक्रमः इत्युक्ते एव पराक्रमवान्, अमितः इत्युक्ते तस्य किमपि कोलमानं नास्ति इति। ओके, तस्य तादृश तत्र वयं किमपि गणनां कर्तुम् अथवा तस्य मापनं, स्केलिङ्ग् मापनं कर्तुं न शक्नुमः, अमित पराक्रमवान् इति। ओके, अत्रैव वियोगः क्रम इति तत्र विभागमपि कुर्वन्ति। इत्युक्ते विशिष्ट पदानि सन्ति, అంటే त्रिविक्रमुडु। ओके, विशिष्ट एकेन पदेन लोकं सर्वं कर्तुं शक्यते वा? भूमि सर्वम् एकं कृतवान्, आकाशं सर्वम् एकं कृतवान्, तदा विशिष्ट पादाः सन्ति, विशिष्ट क्रमः अस्ति इति अपि एकः अर्थः अस्ति। अम्भोनिधिः, अत्र जागरूकतया शृणोतु। अम्भोनिधिः इत्युक्ते सामान्यतया सागरः इति एव अर्थः। ओके, अम्भः इत्युक्ते सागरः, समुद्रः, समुद्रस्वरूपः इति अर्थः। किन्तु अम्भसः, अम्भसाः इति कश्चन वर्गाः सन्ति इति अत्र वदन्ति। इति 4 वर्गाः सन्ति, तान् वदामः अम्भसः इति वदन्ति। ते के इत्युक्ते देवताः इति एकः वर्गः, मनुष्याः इति अपरः वर्गः, पितरः इति अन्यः वर्गः, असुराः इति अन्यः वर्गः। एतान् 4 अपि वर्गान् अम्भसः इति अपि वदन्ति। चतुर्णाम् एते 4 अपि वर्गाः एतस्मिन्नेव सन्ति। ओके, एते 4 वर्गाणां निधिः सः, एतस्य अन्तः एव 4 अपि वर्गाः सन्ति इति एकः अर्थः। अथवा अम्भा शब्दस्य समुद्रः इति अर्थः अस्ति, अतः अम्भोनिधिः इत्युक्ते समुद्रस्वरूपः इति अपि वक्तुं शक्नुमः इति वदन्ति। ओके, अनन्तरम् अनन्तात्मा, अनन्तात्मा इत्युक्ते देशकालपरिमितिरहितः। एषः एतद्देशीयः इति वा, एषः अस्मिन् शताब्दे अस्ति, अस्मिन् काले अस्ति इति वा वक्तुं न शक्नुमः। ओके, अतः अनन्तः अपि च अनन्त आत्मा इत्युक्ते सर्वत्रापि द्रष्टुं न शक्नुमः, किन्तु सर्वव्यापी अस्ति,
सर्वदा भवति इति अनन्तात्मा। महोदधिशयः, अत्र पदत्रयमस्ति। महा उदधिशयः इत्युक्ते महा इत्युक्ते विपरीतमिति भवन्तः जानन्ति। ओके, उदधि इत्युक्ते प्रलयकाले ओके सर्वत्रापि जलमयं यदा भवति तदा एषः कुत्र शयनं करोति? वटपत्रसायी इव एषः तिष्ठति, वटपत्रे शयनं करोति एषः। महा उदधि इत्युक्ते प्रलयकालः, उदधिः इत्युक्ते जलम् इति, उदकम् उदधि। ओके, महा उदधि इत्युक्ते प्रलयकालः, यदा प्रलयसदृशं किमपि सुनामी सदृशं वा यत्किमपि यदि भवति तदा एषः एकस्मिन् पत्रे सुरक्षितः भवति। एषः सुरक्षितः भवति इत्युक्ते वटपत्रसायी इव वक्तुं शक्नुमः इति। शयः इत्युक्ते शयनं कृतवान् इति शयः। कुत्र? पत्रे, वटपत्रे शयनं कृतवान् इति। अन्तकः, भूतान् सर्वान् अन्तं करोति। ओके, इत्युक्ते वयं इदम् उपरि पदे उपरि शब्दे प्रलयम् इति आगतम् इति कृत्वा प्रलयकाले सर्वान् अन्तं करोति, सर्वान् प्राणिनः अपि अन्तं करोति इति अन्तकः। ओके, स्पष्टं वा? जीवः के शरीरेषु क्षेत्ररूपेण तिष्ठति। प्राण इत्युक्ते प्राणस्वरूपः इति। जीवः इत्युक्ते अस्माकं प्राणः इत्युक्ते भगवान् एव इति। विनयिता साक्षी, प्रजानां ये विनयेन भगवतः विषये भवन्ति तान् साक्षीरूपेण एषः पश्यति। ओके, तान् सर्वान् परिशीलयति, अतः विनयिता साक्षी। मध्ये उषक्का कुत्र अस्ति? अस्मि मान्य, अत्र एव। मध्ये एकं पदं विस्मृतवती, भवती न उक्तवती, भवती अपि न पश्यति। पश्यतु, मुकुन्दः इति पदं गतं, केऽपि न उक्तवन्तः। कुत्र? कुत्र? साक्षी मुकुन्दो अमितविक्रमः। अहं केवलं साक्षी इति उक्तवती, अमितविक्रमः इति उक्तवती, मुकुन्दः इति गतम्। इदानीं पुनः यदा पश्यामि दृष्टवती। हलो, सर्वे निद्रां कुर्वन्ति भोः, ये वीडियो न स्थापितवन्तः न वदन्ति। मुकुन्दः शृण्वन्ति यत् इत्युक्ते न पश्यन् अस्मि इति अर्थः वा? द्रष्टव्यं किल। मुकुन्दः इत्युक्ते मोक्षप्रदाता इति अर्थः। ओके, मोक्षं ददाति। मोक्षम् इत्युक्ते किं? वयं यत् स्वातन्त्र्यम् इच्छामः तत् स्वातन्त्र्यं ददाति इति। मोक्षम् इत्युक्ते किं? स्वतन्त्रता। अस्तु, अमितविक्रमः, एतं वयं मापनं कर्तुं गणनं कर्तुं न शक्नुमः, तादृश पराक्रमवान् इति। ओके, अम्भोनिधिः, अम्भसः इति ये चत्वारः सन्ति ते सर्वे अपि एतस्मिन्नेव भवन्ति, अथवा अन्यः अर्थः समहासमुद्रस्वरूपः स्वरूपः। अनन्तरम् अनन्तात्मा, एतस्य आत्मा ओके अपि अनन्तम् अस्ति। एकवारं भवती पश्यति शक्नोति चेत् ఒకసారి చూడుకోండి। ఏమో ఇందులో ఛార్జ్ కూడా తక్కువ ఉంది, రావట్లేదు, జీమెయిల్ రావట్లేదు, అతः మొబైల్ స్వీకృతవతి। ఓకే, అదే అందుకే అనంతాత్మా। ఓకే, తస్య గణనం कर्तुं न शक्नुमः इति, परिमितिः नास्ति इति अर्थः। महोदधिशयः, महोदधि इत्युक्ते महोदधौ शयनं करोति। महोदधि इत्युक्ते प्रलयकाले वटपत्रे शयनं करोति, अतः वटपत्र साई అంటే సాయి అంటే అర్థం ఏంటంటే శయనం కరోతి ఇది అర్థः। అది సాయిబాబా అంటే పాపం శుభ్రంగా పడుకుంటాడు అని, భక్తులు పడుకోనివ్వరు పాపం। ఓకే, మహోదధిశయః
ओके अन्तमात् अन्तकः इत्युक्ते सर्वान् अन्तं करोति ओके अग्रे गच्छामि वा कुत्र स्मः इत्येव न जानन्ति अग्रे गच्छामि वा इति वदामि चेत् किं वदन्ति भवन्तः अस्तु एषा नागतवती वा अमलु अस्मि भवती टेरिबल् इति वदति चेदपि न त्यजामि अतः भवत्याः दर्शनं तु भवितव्यमेव अस्तु यद्यपि सार्थकनामधेयाहं किल अजो महारहः स्वाभाव्यो अजित स्वाभाव्यः जितामित्रः प्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मा त्रिविक्रमः వచ్చిందా पश्यतु ओके అది విభాగం కృపయా పశ్యంతు అజహ ఓకే మహార్హః స్వాభావ్యః जितामित्रः प्रमोदनः अत्र श्लोके किमस्ति मम कुत्रचित् प्रमाद इति अस्ति प्रमोदनः किल प्रमोदनः आनन्दस्वरूपः इति अनन्तरम् आनन्दः अनन्तरं नन्दनः नन्दनः अनन्तरम् आनन्दः आ दीर्घं नास्ति पश्यन्तु तत्र आनन्दो नन्दनो आनन्दः ओके प्रप्रथमम् आनन्दः तृतीयं पदम् अनन्तः सर्वे शृण्वन्ति किल यद्यपि यदा अर्थं वदामि तदा इतोपि स्पष्टं भवति द्वितीयपङ्क्तिः अस्ति आनन्दो नन्दनो आनन्दः यद्यपि तत्र आकारस्य तत्र चिह्नं तु अस्ति एव ओके नन्दः सत्यधर्मा त्रिविक्रमः इति ओके हा अजः इत्युक्ते जः इत्युक्ते वयं पूर्वं बहु पठितवन्तः जन्म प्राप्तवान् इति अत्र आ इति शब्दः ओङ्कारसमानः इति आदि अक्षरम् ओङ्कारसमानम् अस्माकं वयं तु तदपि वयं कदाचित् उक्तवन्तः इति स्मरामि यदि तथा अस्ति तर्हि विष्णोः जातः इत्युक्ते विष्णोः स्वरूपात् जन्म प्राप्तवान् इति अजः कः सः मन्मथः मन्मथः विष्णोः अंशः एव इति ओके ओके मन्मथः किमर्थम् अस्ति इत्युक्ते लोकाभिवृद्धिः सः अस्ति चेदेव लोकस्य वृद्धिः भवति इति महार्हः इत्युक्ते पूजां कर्तुम् इत्युक्ते पूजितुं योग्यः महार्हः ओके स्वाभाव्यः पश्यतु अत्र स्वभावः न स्वाभाव्यः इत्युक्ते स्व अभाव्यः अत्र जागरूकतया पश्यन्तु ओके स्व अभाव्यः इत्युक्ते स्वभावेन अभाव्यः इत्युक्ते जन्मरहितः उत्पत्तिः नास्ति तस्य ओके सः न्याचुरली सः जन्म न प्राप्नोति इति स्वाभाव्यः उत्पत्तिः नास्ति इति जितामित्रः अत्रापि जिता अमित्रः अमित्रः इत्युक्ते किम् मित्रः मित्रः मित्रम् इत्युक्ते जानन्ति अमित्रः इत्युक्ते किं भवति शत्रुः शत्रुः गस् कृत्वा एव वदन्तु इति एव वदामि अमित्रः इत्युक्ते जित अमित्रः इत्युक्ते शत्रून् जितवान् अत्र किं शत्रुः इत्युक्ते रागद्वेषादि अन्तः शत्रून् जितवान् इति ओके व्यक्तौ ओके मनुष्यस्य अन्तः यत्
रागः द्वेषः ओके अटैच्मेण्ट् इति वा अथवा तस्य किमपि तत्र द्वेषः इति वा एतत् द्वयमपि एषः जितवान् అంటే ఆయన జయించటం అని కాదు తం ఏ ఆరాధనం కుర్వంతి సహ ప్రజాः अपि तत् स्थानं नयति भगवान् अस्माकमपि तत् स्थानं नयति इति अपि अर्थः ओके अत्र उदाहरणमपि एकं शङ्कराचार्यस्य एकस्मिन् अस्ति अन्तःशत्रवः इत्युक्ते रावण कुम्भकर्णादि बाह्यशत्रून् जितवान् इति वस्तुतः वयं बाह्य यदि पश्यामः रावणं जितवान् इति वदन्ति किन्तु रावणः इत्युक्ते किमपि नास्ति अस्माकं मनः एव ओके रामायणस्य सर्वस्यापि अन्तः कथा अपि अस्ति ओके ओके रामः परमात्मा इति ओके सीता जीवः इति रावणः मनः इति ओके मनः जीवं नयति रावणः सीतां नयति जीवः भगवतः समीपम् आगन्तुम् इच्छति अतः सीता रामस्य कृते निरीक्षणं करोति रामं प्रार्थयति मध्ये हनुमान् यः अस्ति सः गुरुः इति वदन्ति एतत् श्रीभाष्यम् अपराचार्याणां तत्र व्याख्याने किञ्चित् स्पष्टम् अवगच्छति ओके रामायणस्य हनुमान् गुरुः इति सीता तत्र रावणेन नीता अस्ति रामस्य कृते निरीक्षते इत्युक्ते सीता जीवः अस्ति रावणः मनः अस्ति मनः जीवं भगवतः साक्षात् दूरं करोति ओके मनः अस्माकं मनः एव अस्मान् भगवतः साक्षात् दूरं नयति यदा दूरं गच्छति तदा पुनः आगन्तव्यम् इत्युक्ते मध्ये गुरुः आवश्यकम् अत्र गुरुः वा भवतु किमपि अस्माकं साधनं किमपि अस्माकं साधना यदस्ति तत् हनुमान् इति सः आगत्य पुनः जीवं भगवता सह मेलयति इति रामायणस्य अन्तः कथा रेपु क्लास् उंदि नान्न तावता भवति वा सरि अत्रैव अस्ति सा अस्तु क्षम्यताम् अत्र एतत् स्पष्टं किल अतः अन्तः शत्रून् जयति इति अत्र जितामित्रः इति रागद्वेषादि अन्तःशत्रून् जयति इति अर्थः अत्र रावणः कुम्भकर्णः इत्यादिकं प्रमोदनः नित्यम् आनन्दम् अनुभवति ओके आनन्दः आनन्दस्वरूपः एतस्य द्वयोः कः भेदः ओके प्रमोदनः इत्युक्ते नित्यम् आनन्दम् अनुभवति ओके आनन्दः इत्युक्ते आनन्दस्वरूपः इत्युक्ते अस्माकं कृते आनन्दम् अपि ददाति अतः सः यदि साक्षात् आनन्दस्वरूपः नास्ति तर्हि अस्माकं कृते किं ददाति ओके अतः सः आनन्दस्वरूपः अनन्तरम् ओके अन्तिमम् अस्ति नन्दनः इत्युक्ते पुनः नन्दनः इत्यपि आगतं वा भवतु तर्हि तत् करोतु शट् डौन् करोतु पिधानं करोतु भवती पिधानं करोतु अस्तु అయితే अनन्तरम् आत्मानन्दः नन्दनः इत्युक्ते प्राणिः ओके प्राणीन् ओके सर्वानपि आनन्दं कल्पयति तदेव ओके आनन्दकल्पकः आनन्द तत्र दाता सर्वमपि आनन्दस्वरूपः इति अपि अर्थः आनन्दः इति उक्तम् अत्र आनन्दः इत्युक्ते सम्पूर्णं भिन्नम् आपोसिट् मीनिङ्ग् आगच्छति किल आनन्दः इत्युक्ते किं तत्र पूर्वं नन्दनः इत्युक्ते प्राणिनां कृते आनन्दं ददाति इति उक्तवन्तः आनन्दः इत्युक्ते किं
आनन्दं नास्ति इति మరి किमर्थं कुत्र आनन्दं नास्ति इत्युक्ते केवलं वैषयिक इत्युक्ते मेटीरियल् वर्ल्ड् उपरि केवलम् आनन्दः नास्ति इति अत्र अर्थः स्वीकरणीयः। वैषयिक सुखं नास्ति इति अर्थः इति वदन्ति। अनन्तरं सत्य मध्ये अन्यदपि अस्ति वा? तदेव उक्तं किल। सत्यधर्म अभवत् किल। आनन्द अभवत् नन्द अभवत्। तृतीयमेव उक्तवती आनन्दः इति। तृतीयम् आनन्दः नास्ति। भवती तदेव परिष्करोतु इति उक्तम्। आनन्द नन्दनो आनन्दः। स्पष्टं वा? आनन्दनन्दनो आनन्दः इति पठनीयं ये वयं भाषां जानीमः। अत्र तृतीयम् आनन्दः इति वयं न पठामः। अस्तु, यदि आनन्दः इति भवति पूर्वम् उक्तः एव अर्थः पुनः वक्तव्यं, किन्तु आनन्दः इति अपि एकः शब्दः अस्ति। तस्य अर्थः तु ओके लौकिकविषयेषु आनन्दः नास्ति इति। इत्युक्ते लौकिकम् इत्युक्ते मेटीरियल् सर्वं तिरस्करोतु इति अर्थः नास्ति। ओके, अस्माकं दृष्टिः किञ्चित् भगवतः उपरि अपि भवतु इति तात्पर्यं, तावदेव। अनन्तरं सत्यधर्मज्ञानादिस्वरूपः इति। त्रिविक्रमः स्वर्ग मर्त्य पाताललोकान् व्याप्तवान्। व्याप्तः स्वर्गलोकम् अभवत्, मर्त्यलोकम् अभवत्, पाताललोकमपि अभवत्। त्रिविक्रमावतारं किल, तत्र वामनावतारं। त्रिपाद त्रिविक्रमुडु कादु, वामनावतारः। ओके, अदे तत्र इति त्रिविक्रमः अभवत् वा? सः श्लोकः समाप्तम् इति भाति। स्पष्टं वा? अग्रे गच्छामि वा? त्रिविक्रमः एकवारं वदतु। त्रिविक्रमः तदेव स्वर्ग मर्त्य पाताललोकानपि व्याप्तवान् तस्य पराक्रमेण। उदाहरणं वामनावतारः। सम्यक्, अस्तु, उत्तमम्। अनन्तरम् अग्रे गच्छामि। एतस्य इतोपि विवरणं न आवश्यकं, सर्वं किमपि कठिनशब्दः नास्ति। महर्षिः एतत् अग्रे गच्छामि। किमपि भवतु वा? भगवद्गीता मन्ये। कः समयः कः अस्ति? मम एतत् मोबैल् मध्ये न दृश्यते। भवन्तः वदन्तु समयः कः अस्ति? 9:40 अस्ति वा? तर्हि अन्यदेकं वदामि वा अत्र स्थगयामि वा? भगवद्गीतां गच्छामः वा? भगवद्गीता गच्छामः। एतत् डिप्लोमेटिक् जनाः किमपि न वदन्ति। गच्छामि वा मास्तु वा? आं गच्छामः मन्ये। तर्हि अत्र स्थगयामि। अहं 59 इति लिखितवती, किन्तु 56 एव उक्तवती। कृपया ओके मन्ये 57 फिनिश् कृत्वा गच्छामः। वदामि वा? वदतु। महर्षिः कपिलाचार्यः कृतज्ञो मेदिनीपतिः त्रिपदः त्रिदशाध्यक्षो महाशृङ्गः कृतान्तकृत्। केवलं वदामि, यद् आवश्यकं श्वः पुनः वदामि। अत्र किमपि कठिनं नास्ति। महर्षिः कपिलाचार्यः एषः एव। यतः इत्युक्ते कपिलाचार्यस्य सिद्धानां कपिलो मुनिः अहम् इति भगवान् एव भगवद्गीतायां कदाचित् उक्तवान् कस्मिंश्चित् तत्र अध्याये। ओके, सिद्धाः सिद्धपुरुषाः ये सन्ति तेषु अहं कपिलः अहमेव इति। अतः महर्षिः कपिलाचार्यः एषः एव। अत्र अन्यदपि अस्ति। ऋषुलु इत्युक्ते मन्त्रद्रष्टारः, महर्षयः इत्युक्ते समस्तवेदद्रष्टारः। पश्यन्तु, महर्षिशब्दस्य ऋषिशब्दस्य भेदः। ऋषिः इत्युक्ते मन्त्रं दृष्टवन्तः इति ऋषयः।
गायत्री मन्त्रं विश्वामित्र गायत्री इति किमर्थं वदन्ति? गायत्री मन्त्र एकं मन्त्रं तस्य मनसः बहिः आगतम्, अतः तस्य विश्वामित्र गायत्री इति। अतः सः ऋषिः। ओके, ऋषयः इत्युक्ते अर्थः मन्त्रद्रष्टारः। ओके, अनन्तरं महर्षयः इत्युक्ते किम् इत्युक्ते वेदद्रष्टारः, सर्वं वेदं सर्वं दृष्टवन्तः इति। ओके, यत् वेदम् इत्युक्ते किं, साक्षात् नारायणः एव, तमेव दृष्टवन्तः इति। अस्तु, तत्र महर्षिः कपिलाचार्यः अहम् इति। कृतज्ञः इत्युक्ते कृतं ज्ञः इत्युक्ते कृतं जानाति। वयम् अस्माकं व्यवहारे कृतज्ञशब्दस्य वयं किं वदामः इत्युक्ते कृतं कार्यं ज्ञातव्यं, ज्ञप्तौ भवितव्यं, स्मर्तव्यम् इति वयं वदामः सर्वदा। कृतज्ञ इति शब्दस्य कृतस्य कार्यस्य स्मरणं भवतु इति। अत्र अन्यदपि अर्थं वदन्ति। कृतं कार्यम् अत्र ज्ञः इत्युक्ते ज्ञानस्वरूपः इत्युक्ते भगवान् यत् सृष्टिं कृतवान्, अतः सः ज्ञः इत्युक्ते ज्ञानस्वरूपः। ओके, सृष्टेः निर्माणं कृतवान् इति कारणात् सः ज्ञानस्वरूपः, अतः कृतज्ञः। अत्र कृता इति शब्दस्य किं चिन्तनीयं? सृष्टेः करणं, सृष्टिं कृतवान् इति। ओके, निर्मितवान्। मेदिनीपतिः, मेदिनी इत्युक्ते भूमिः इति अर्थः। अनन्तरं त्रिपदः, वयं पूर्वमपि पठितवन्तः। त्रीणि पादानि, यदि पादः इति शब्दं स्वीकरोति, त्रयः पादाः इत्युक्ते विक्रमः, तत्र वामनावतारः इति अस्ति। अनन्तरं त्रिदशाध्यक्षः, एतद् आवश्यकं। त्रिदशाध्यक्षः, त्रिदशः इत्युक्ते किं? जाग्रत्, स्वप्न, सुषुप्ति, एतत् विशेषार्थः अस्ति। ओके, जाग्रदवस्था इत्युक्ते किं? वयं किञ्चित् अवेकनिङ्ग् किल, सर्वत्र वयं जागरूकया, जागरणम् इति। ओके, सर्वं वयं पश्यन्तः भवामः। स्वप्नम् इत्युक्ते किं? निद्रायां पश्यामः। सुषुप्तिः इत्युक्ते किं? निद्रां कुर्मः किन्तु किमपि न स्वप्नं भवति, न किमपि अवेकनिङ्ग् भवति, कस्मिंश्चित् स्तरे भवामः। एतत् त्रिदशाः अपि, त्रिदशानामपि अध्यक्षः भगवान् इति। ओके, त्रिदशाः अपि तस्य प्रभावेण एव भवन्ति। महाशृङ्गः, मान्य एतत् स्त्री इति अस्ति, स्त्रीदशा। तदेव किल, सन्धिः गच्छति किल अम्मा, त्रिपदः त्रिदशा इति। ओके, ओके, त्रिपदः इति विसर्गः भवति, अतः त्रिदशा इति भवति, रैट्। ओके, अनन्तरं महाशृङ्गः। शृङ्गः इत्युक्ते सर्वे जानन्ति किल, शृङ्गं कोम्मुलु इति वदन्ति। महाशृङ्गः इत्युक्ते अत्र वदन्ति प्रलयकाले महासमुद्रे महामत्स्यरूपं धृत्वा तस्य शृङ्गेण एकं नावं सः, एका नौकायाः निर्माणं कृतवान्। ओके, इत्युक्ते नौकया जनानां रक्षणं कृतवान् इति। मत्स्यावतारे शृङ्गेण नौकां धृतवान् इति एव ఇక్కడ अर्थः। ओके, अत्र केवलं महाशृङ्गः इति शब्दस्य मत्स्यावतारे नौकाम् एकं सः धृतवान्। ओके इति। कृतान्तकृत्, पुनः अत्र शब्दत्रयम् अस्ति, कृता अन्त कृत्। ओके, इत्युक्ते अत्र किं? सर्वमपि अन्तं करोति इति अर्थः। सृष्टेः सर्वमपि
सः पुनः सर्वेषां यदा परिपक्वता भवति तस्य अन्तमपि सः एव करोति। ओके इति अन्यदपि अस्ति इति कृतं सृष्टेः अन्तकृत् संहारकर्ता इति अपि अर्थः अस्ति। कृतान्त इति यमस्यापि नाम अस्ति। कृतान्तः इति यमस्य नाम। कृतान्त कृत् इत्युक्ते यममेव जितवान् इति अपि एकः अर्थः। कृपया स्मरन्तु कृतान्त इति शब्दस्य यमः इति अपि अर्थः अस्ति। यममेव अन्तं करोति इत्युक्ते तावत् शक्तिमान् इति। ओके अतः कृतान्तकृत् कृतान्तम् अत्र कृत् इति ओके जितवान् इति अर्थः। अस्तु एतद् वयं पुनः परिशीलयामः।